सत्सनम व्याकरणं लोकं तस्मै पाणिनेय नमः रामाय राम भद्राय रामचंद्राय वेदसे रघुनाथाय रमथाय सीताया पतये नमः पति समास एव इति सूत्रेण पति शब्दः समासे एव भिसंज्ञां लभते पति शब्दस्य केवल पति शब्दस्य भिसंज्ञा नास्ति समासे तु भूपतये भिसंज्ञा भवति उदाहरणं भूपतये इति इदानीम् अत्र संदेहः रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः इत्यर्थः पतये इति शब्दः कथं सिद्ध्यति केवल पति शब्दस्य शेषोख्य सखी इति सूत्रेण घिसंज्ञा नास्ति घिसंज्ञायाः अभावे घिसंज्ञा प्रयुक्तं कार्यं घेर्निति इति गुणः न प्राप्नोति गुणः न भवति चेत् एजोयवायावः इत्यनेन अयादेशः न भवति पतये इति रूपं न सिद्ध्यति पत्ये इति वक्तव्यम् तर्हि अस्मिन् श्लोके पतये नमः इति कथम् इति चेत् पतिरत्र आख्यातः इति उच्यते पति इति शब्दः द्विधा युत्पद्यते पाति रक्षति इति पतिः एकः प्रसिद्धः अत्र श्लोके पति इति प्रातिपदिका तत्करोति तदाचिष्टे इति सूत्रेण निच् प्रत्ययः इष्टवद्भावेन विरोपः पत् इ पति इति जातम् अयं पति इति इदानीं शब्दः धातुः सनाद्यन्ता धातवः इति सूत्रेण अस्य धातुसंज्ञा भवति धातुसंज्ञायाम् अच इह इति एकं पौणादिकं सूत्रमस्ति अस्य सूत्रस्य अयमर्थः अजन्ता धातोः इ प्रत्ययः स्यात् इति तदा पति इ इति जाते इदानीं नेरणिति इति सूत्रेण पति इति इकारस्य लोपे पति इति भवति इदानीं अयं पति इति शब्दः इदं प्रातिपदिकं तस्मात् सुदुत्पत्तिः पतिः इति रूपं सिद्ध्यति अस्य पति इति प्रातिपदिकस्य चतुर्थी विभक्ति एकवचन विवक्षाया शेषोग्य सखि इति सूत्रेण घिसंज्ञाया इदानीं घेर्निति इति सूत्रेण गुणे पते चतुर्थी विभक्तौ पते ए इति स्थिते इदानीं एचोयवायावः इत्यनेन अयादेशे पतये इति रूपं सिद्ध्यति पाति रक्षति इति यः शब्दः वर्तते तत्र तु पत्ये इत्येव रूपम् अत्र श्लोके यः पतिशब्दः गृहीतः तस्य शेषोख्यसखि इति सूत्रेण घिसंज्ञा नैव भवति कारणमिदमस्ति लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति अत्र श्लोके यः पतिशब्दः वर्तते सः लक्षणेन लाक्षणिकः नाम सूत्रेण निष्पन्नः अच इह इति सूत्रेण इ प्रत्ययान्तः अयं शब्दः यः प्रसिद्धः रक्षणार्थकः पति स्वाम्यर्थकः पति इति शब्दः वर्तते सः प्रतिपदोक्तः अतः पतिसमासे एव इति सूत्रे प्रतिपदोक्तः पतिशब्दः विहितः गृहीतः अतः तस्यैव घिसंज्ञा न भवति अस्य अच इह इति सूत्रेण निष्पन्नः यः पतिशब्दः वर्तते अस्य घिसंज्ञा भवत्येव अतः पतये इति रूपं सिद्ध्यति अत्र पतिशब्दस्य पतिं करोति इति अर्थः स्वीक्रियते इत्युक्त्वा